देवताकर्या सिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अंत्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। या इदं पठते नित्यं ऋणमोचनसंज्ञितम् अनृणी जायते सच्चोदनं శీఘ్రమవాప్నుయాత్। ఈ స్తోత్రాన్ని అప్పుల బాధతో ఉన్నవాళ్ళు కానీ ఆర్థిక ఇబ్బందులతో ఉన్నవాళ్ళు సాయంకాలం పఠిస్తే ఫలితం లభిస్తుంది।